येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। इदानीं वयं गतदिवसे एतावत्पर्यन्तं दृष्टवन्तः। एतद् पूर्वसूत्रं जान्तनशां विभाषा इति सूत्रपर्यन्तम् अस्माकम् अध्ययनं जातम्। जान्तनशां विभाषा इति भवन्तः जानन्ति, त्वा प्रत्यय प्रकरणं चलति। तत्र अहम् उक्तवान्, त्वा प्रत्यये तु तत्र बहु विशेषनियमाः सन्ति, तस्य विषये अस्माकं विवरणं चलति। इदानीं तत्र आनुषङ्गिकसूत्राणि प्रतिपादयन्तः स्मः वयम्। तत्र जान्तनशां विभाषा इति सूत्रोत्तरम् अग्रिमं सूत्रं जहातेश्च त्वि इति अग्रिमं सूत्रमस्ति। जहातेश्च त्वि इति इदानीं कस्यापि जहादेश्च त्वि इति अग्रिमं सूत्रम्। तत्र वयं पश्यामः तत्र किं किम् अस्ति, किं प्रतिपादयति इति वयं पश्यामः। तत्र जहातेश्च इति अस्ति। जहातेः इति षष्ट्यन्तं पदमस्ति। जहातेः इति षष्ट्यन्तं पश्यामः, सूत्रं पश्यामः वयं। जहातेश्च इति सूत्रम् एकक्षणं सूत्रसङ्ख्या जहातेः च त्वि इति त्रिपदं सूत्रम्। जहातेः च त्वि इति त्रिपदं सूत्रम्। जहातेः इति षष्ठी एकवचनं, तदनन्तरं तच इति अव्ययपदम्, अनन्तरं त्वि इति सप्तमी एकवचनम्। एवं तस्य क्रमः। जहातेः च त्वि इति अस्ति। अनुवृत्ति अस्ति। तत्र अनुवृत्ति हि इति अनुवर्तते। हि इति दधातेर्हिः इति सूत्रं, तत्सूत्रं वयं पूर्वं दृष्टवन्तः। दधातेर्हि इति सूत्रं, तस्मात् सूत्रात् हि इति तत्र अनुवर्तते। तत्र किति इति च अस्ति। सूत्रार्थः एवमस्ति। जहातेः अङ्गस्य, जहाति इति अस्ति, तस्य अङ्गस्य जहातेः इत्युक्ते तत्र किमस्ति, ओहाक् त्यागे इति धातुः अस्ति, तस्य उल्लेखः अस्ति। जहातेः इत्यस्य आशयः एवमस्ति, ओहाक् त्यागे इति धातुः, तस्य उल्लेखः अस्ति तत्र। तस्मात् इत्यर्थः। ओहाक् त्यागे इति धातु, जहातेः इति जुहोत्यादिगणीय ओहाक् त्यागे इति धातोः ग्रहणं करणीयम् अस्माभिः अत्र। तत्रापि एवमस्ति। हा इति धातु पुनः अन्यदपि अस्ति। ओहाङ् गतौ इत्यपि धातुः अस्ति। ओहाङ् गतौ इत्यपि अस्ति। तस्य ग्रहणम् अत्र न करणीयं, तदपि अस्ति। तत्र उभयमपि अनुबन्धलोपे हा इत्येव अवशिष्येत। ओहाक् त्यागे इति धातोः अपि हा इत्येव अवशिष्येत। अनन्तरं ओहाङ् गतौ इति धातोः अपि हा इत्येव अवशिष्येत। तस्मात् अत्र हा इति ओहाक् त्यागे इति धातोः ग्रहणम् अस्माभिः करणीयम् इत्यर्थः तत्र इति तस्य आशयः। तर्हि तदस्ति, तदभवत्। तदनन्तरं तस्मात् जहातेः इत्यस्य आशयः ओहाक् त्यागे इति इत्यस्य ग्रहणं करणीयम् इति तस्य अर्थः। तदभवत्। तदा वयम् अग्रे गच्छामः। तर्हि तत्र एवम् अस्ति। आनुषङ्गिकं सूत्रमस्ति, सप्तमाध्यायस्य चतुर्थपादस्य सूत्रमस्ति। तत्र भवन्तः द्रष्टुं शक्नुवन्ति, पश्यन्तु। तत्र एवमस्ति। ओहक् इति त्वाप्रत्यये परे जुहोत्यादिगणीय हा धातोः स्थाने हि इति आदेशः भवति इति सूत्रार्थः। पश्यतु, जहातेः अङ्गस्य हि इत्ययम् आदेशः भवति त्वा प्रत्यये परतः इति सूत्रार्थः। जहातेः
अङ्गस्य हि इत्ययम् आदेशः भवति त्वा प्रत्यये परतः इति सूत्रस्य अर्थः। एवं तत्र अस्ति। तत्र वयं पश्यामः हित्वा इति तत्र उदाहरणं दत्तमस्ति। हित्वा इति अस्ति, पश्यतु। हित्वा राज्यं वनं गतः इति। हित्वा इत्युक्ते त्यक्त्वा इत्यर्थः। हित्वा इति हा त्यागे, त्यक्त्वा इत्यर्थे हित्वा इति प्रयोगः भवति, त्यागार्थे अस्ति। हित्वा इति अस्ति। हो हाक् त्यागे इति धातुः भवति। ओ हाक् त्यागे इत्यत्र हा इति धातुः भवति। ओ हाक् हा इति धातुः भवति, तस्मात् त्वा इति प्रत्ययः भवति। स्पष्टं। हा इत्यस्य स्थाने हि इति आदेशः भवति, तर्हि हि त्वा इति रूपं भवति। हित्वा इत्युक्ते त्यक्त्वा इत्यर्थः इति तत्र अन्य सर्वं भवन्तः जानन्ति। तत्र सुप्रत्ययः, तत्र अव्ययसंज्ञानन्तरं तस्य अव्ययादाप्सुपः इति सूत्रेण तत्र सुप्रत्ययस्य लोपः इत्यादिकं यथा पूर्वं तत्र सर्वं भवति इत्यर्थः। एवं ओहाक् इति तत्र प्रयोगः। ओहाक् त्यागे इति सूत्रस्य हित्वा इति प्रयोगः भवति। हित्वा इति तस्य प्रयोगः तदेकमस्ति। तदनन्तरं पुनः तत्र अग्रे किञ्चित् प्रतिपादयति। यदा पश्यतु हित्वा इति हाङ्गस्तु, हाङ्गः इत्यस्य तदेव अहम् उक्तवान्। तत्र हाङ्गः इत्युक्ते ओहाङ्ग, ओहाङ्ग धातु, ओहाङ्ग धातु गतौ इत्यर्थे अस्ति। ओहाङ्ग धातु तत्र तस्य तु ओहाङ्ग धातोः तु किं भवति, हित्वा इति रूपं न भवति। तत्र हा धातुः अस्ति, तस्मात् त्वा प्रत्यये तत्र हात्वा इत्येव रूपं भवति। तत्र हात्वा इत्येव रूपं भवति। तत्र किञ्चित् म्यूट् करोतु करुणा। तत्र एवं प्रयोगः भवति, हात्वा इति प्रयोगः भवति। तर्हि एवं द्विधा तत्र अस्ति। तत्र हा धातु त्यागार्थे चेत् हित्वा, हा धातु गमनार्थे चेत्, गत्यर्थे चेत् हात्वा इति रूपद्वयं तत्र भवति इति तस्य तदेव तद् दर्शयितुमेव आचार्यः हात्वा इति दत्तं। तन्मध्ये एकस्य सूत्रस्य स्मारणमपि आचार्यः अत्र कारयति। किं सूत्रमस्ति? अधोजग्धिः इति तत्र सूत्रं स्मारयति। पश्यतु, अधोजग्धिर्ल्यप्ति किति इति सूत्रमस्ति। अधोजग्धिर्ल्यप्ति किति इति सूत्रमस्ति। तत्र एवमस्ति, तस्य अर्थः एवमस्ति, अधः जग्धि आदेशः भवति लेपि परतः, तकारादौ च किति प्रत्यये परतः इत्यपि आचार्यः उक्तवान्। अध धातु, अधोजग्धिः, अधभक्षणे इति धातुः अस्ति। अधभक्षणे इति धातोः त्वा प्रत्यये परे अधभक्षणे इति धातु, अधभक्षणे इति धातोः किं भवति? एतत् सर्वं बहु महत्त्वपूर्णं। तत्र त्वा प्रत्यये परतः तत्र किं भवति? अध धातु, अध धातोः त्वा प्रत्यये परे जग्धि इति आदेशः भवति। तस्य स्थाने जग्धि त्वा इति भवति। तस्य पुनः इकारस्य इत्संज्ञा लोपे तत्र किं भवति? जग्ध इति भवति इकारलोपे। तदनन्तरं त्वा इति भवति, जग्ध्वा इति भवति। जग्ध त्वा इति जग्ध त्वा इति तिष्ठति। त्वा प्रत्ययस्य तकारस्य स्थाने धकारादेशः भवति, जग्ध्वा इति भवति, डबल् धकारः भवति। तदनन्तरं पूर्वधकारस्य किं भवति? झषस्तथोर्दोर्धः इति एकं सूत्रं। बहुवारम् एतत् अहम् उक्तवान् अस्मि एतत् सूत्रं। तेन किं भवति? ज ध इति भवति, अनन्तरं ध्वा इति भवति। तत्र तकारस्य स्थाने धकारादेशः भवति। इदानीं पूर्वधकारस्य स्थाने झलां झषि इति सूत्रेण नियमानुसारं तत्र धकारादेशः भवति। धकारादेशः भवति चेत् तत्र किं भवति?
एवं भवति, जग्द इति भवति, जग्द इति तत्र भवति, जग्द इति भवति चेत् एवं रूपं भवति, जग्ध अनन्तरं ध्वा इति भवति। तत्र पश्यतु, एतद् मिलित्वा जग्ध्वा इति रूपं भवति, एवं भवति, जग्ध्वा इति रूपं भवति, जग्ध्वा इति जस्त्वं भवति, जग्ध्वा इति रूपं भवति। तत्र तत्र एवमस्ति, जग्ध्वा इति भवति, तत्र एवं तत्र नियमः अस्ति। तदनन्तरं एतावदेव अस्ति, तत्र तद्विशेष एकसूत्रस्य स्मारणम् आचार्यः कारितवान्, तत्र जग्ध्वा इति रूपं दर्शितवान्। तदनन्तरं पुनः तत्रापि धकारस्य लोपः भवति चेत् एकः पक्षः अस्ति, तद्भिन्नम् अस्तु। पश्यतु, अधधातु, अधधातोः क्त्वा प्रत्यये परे जग्ध्वा इति रूपं भवति। तर्हि एकैकस्य वैशिष्ट्यम् आचार्यः तत्र प्रतिपादयति। तदनन्तरम् एतावत्पर्यन्तं त्वा प्रत्ययविषयः प्रतिपादितः। तदनन्तरं पुनः अग्रे आचार्यः तत्र ल्यप् आदेशविषये प्रतिपादयितुम् आरभते। अर्थात् यत्र भवन्तः जानन्ति उपसर्गसहितधातोः त्वा इत्यस्य स्थाने ल्यप् इति आदेशः भवति इति नियमः। तत्र ल्यपन्तशब्दानां विषये इदानीम् आचार्यः तत्र प्रतिपादयितुम् आरभते। लबन्तविषयाः तत्र प्रतिपादयन्ति इति अग्रे। तत्र महत्त्वपूर्ण केचन विषयाः सन्ति। तत्र प्रथमं सूत्रं, तत्र आदौ प्रथमं सूत्रमस्ति, समासे अनन्यपूर्वे त्वः ल्यप् इति प्रथमं सूत्रं तत्र अस्ति। किमस्ति? समासे अनन्यपूर्वे त्वः ल्यप् इति प्रथमं सूत्रं तत्र अस्ति। समासे अनन्यपूर्वे त्वो ल्यप् इति सूत्रं वयम् अत्र पश्यामः। एकक्षणम्। पश्यतु, कति पदानि सन्ति सूत्रे। समासे इति एकं पदम्, अनन्यपूर्वे इति अपरं पदं, त्वः इति षष्ठी एकवचनं, ल्यप् इति अस्ति। तत्र न नञ्, न नै अनै इति अस्ति। न नै अनै, अनञ् पूर्वं यस्मिन् सः, अनै पूर्वः इति तस्य समासः। अनञ् पूर्वं यस्मिन् स नै, अनञ् पूर्वः तस्मिन् इति समासे सप्तम्यन्तम्, अनञ् पूर्वे इति सप्तमी एकवचनं। तत्र त्वः इति अस्ति। यत्र समासः भवति तस्मिन् समासे यदि पूर्वपदं नै विहाय अन्यत् किमपि भवति, समासः समासे अनन्यपूर्वे त्वा इत्येतस्य ल्यप् इत्ययम् आदेशः भवति इति सूत्रार्थः। तत्र समासः भवति। यस्मिन् समासे पूर्वपदं नै इति निषेधार्थक नै इति त्यक्त्वा अन्यत् किमपि भवति, नै से नै इत्यस्मात् भिन्नं यदि अन्यत् अव्ययम् आगच्छति, तत्र किं भवति? तस्मात् समासात् धातोः परे यः त्वा प्रत्ययः भवति तस्य स्थाने ल्यप् इति आदेशः भवति इति उक्तम्। किमस्ति? समासे अनन्यपूर्वे त्वा इत्येतस्य ल्यप् इत्ययम् आदेशः भवति। सामान्यतः वयं यदा वयं पाठयामः बालकान्, तत्र वयं वदामः यदा उपसर्गपूर्वक धातोः ल्यप् प्रत्ययः भवति इति वयं पाठयामः। सामान्यतः पाठनस्य सम्प्रदायः एवं भवति। यदि केवलधातुः अस्ति चेत् तत्र क्त्वा भवति, अन्य उपसर्गसहित अस्ति चेत् ल्यप् भवति इति वयं पाठयामः। परन्तु तस्य नियमः तथा नास्ति। तत् केवलम् एकं व्यावहारिकं वक्तुं सरलतया, परन्तु एवमस्ति नियमः। नियममेवमस्ति, कथम्? अव्ययपूर्वपदे अनै समासे त्वः ल्यप् आदेशः भवति इति तत्र सूत्रार्थः। अव्ययपूर्वपदे अनै समासे त्वो ल्यप् आदेशः भवति। अर्थात् यस्मात् कस्मादपि धातोः पूर्वम् अव्ययशब्दः भवति, अनन्तरं समासः भवति।
समासः भवति तत्र तादृशसन्दर्भे तत्र किं भवति इत्युक्तं त्वा प्रत्ययस्य स्थाने ल्यप् इति आदेशः भवति इति सूत्रार्थः। तत्र विषयः अत्यन्तं सरलविषयः, परन्तु तत्र द्रष्टव्यं भवति अस्माभिः तत्र कथं प्रक्रिया भवति इति। तत्रापि पुनः नै आगच्छति चेत् तत्र तु न भवति। नै यदि समासः भवति, नै समासः यदा यदा उदाहरणं पश्यामः वयं, यदा कृ धातु, कृ धातोः यदि नै इति भवति चेत् आकृ इति भवति, तर्हि आकृत्वा अकृत्वा इत्येव भवति, तत्र तु ल्यप् न भवति। यत्र नै भवति तत्र तु न भवति। यदा तत्र भिन्नं यदा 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 अत्र उदाहरणाद्वयं पश्यामः, प्रापूर्वक कृ अस्ति चेत् प्रकृत्या इति भवति, परन्तु अपूर्वक नै पूर्वक कृ अस्ति चेत् अकृत्वा इति भवति। तत्र एतत् न भवति, ल्यप् न भवति। किमर्थं? तत्र नियमः स्पष्टः अस्ति। कः नियमः स्पष्टः अस्ति? यदि नै यदि पूर्वम् अस्ति चेत् तत्र किं न भवति, तत्र ल्यप् आदेशः न भवति इति तत्र नियमः अस्ति। तस्मात् नै इति अव्ययमस्ति। तदा नै भिन्न अनन्तरं नञ् तस्य समानं यदि अव्ययः इति अर्थः, पर्युदासग्रहणमस्ति। तत्र वस्तुतः वयं जानीमः, यदा यदा वयं जानीमः, यदा तत्र निषेधस्य तत्र द्विधा तत्र प्रयुज्यते, अर्थात् किं पर्युदासः इत्यपि एकः नियमः अस्ति, अनन्तरं प्रसज्यप्रतिषेधः इत्यपि नियमः अस्ति। अर्थात् नञ् इति इत्यस्य द्विधा प्रयोगः भवति। अर्थात् किं भवति? नञ् इत्यस्य अर्थद्वयं, पर्युदासः अनन्तरं प्रसज्यप्रतिषेधः इति द्वयं। पर्युदासस्य अर्थः एवमस्ति, तद्भिन्न तत्सदृशस्य ग्रहणं भवति। अनञ् समासः इत्युक्ते तत्र पर्युदासग्रहणम् इत्युक्ते नञ् भिन्न अव्ययानां ग्रहणम् इति करणीयं। यदा पर्युदासप्रयोगस्य एवम् अर्थः भवति, पर्युदासग्रहणस्य तद्भिन्न तत्सदृशग्रहणं, तत्सदृश इति नै इति अनै इति यदि वयं वदामः, तद्भिन्न इत्युक्ते नञ् भिन्न, तत्सदृशम् इत्युक्ते किमस्ति? नै इति अव्ययमस्ति, तत्सदृशम् इत्युक्ते अन्येषाम् अव्ययानाम् इत्यर्थः। तर्हि नै भिन्न अव्ययानां समासिकरूपं भवति। तस्मात् परे यः त्वप्रत्ययः भवति तस्य स्थाने ल्यप् आदेशः भवति इति। अन्यथा अव्ययपूर्वपदे इति कुतः अर्थः प्राप्तः? अव्ययपूर्वपदे अनै समासे इति अव्ययपूर्वपदे इति सूत्रे तु नास्ति। अव्ययपूर्वपदे इति कथं प्राप्नोति तत्र अर्थं? तस्य कृते किञ्चित् शास्त्रम् अस्माभिः द्रष्टव्यं। तत्र किमस्ति? नै इत्यस्य अर्थद्वयं, पर्युदासः इति एकः अर्थः, प्रसज्यप्रतिषेधः इति एकः अर्थः। प्रसज्यप्रतिषेधार्थं वयं पार्श्वे स्थापयामः। अत्र पर्युदासः इत्यर्थः, नै इति पर्युदासः। पर्युदासाश्रयणं नाम किं भवति? नै न भवति, नै भिन्न, नै भिन्न तत्सदृश, तद्भिन्न तत्सदृश इत्युक्ते नै इत्यस्मात् भिन्न तत्सदृश इत्युक्ते नै इति अव्ययमस्ति, तत्सदृशम् इत्युक्ते अन्य अव्ययानि इत्यर्थः। तर्हि एवं तत्र किं किं भवति? तद्भिन्न तत्सदृशग्रहणम् इत्युक्ते नै विहाय अन्येषाम् अव्ययानां तत्र पूर्वत्वमस्ति, अन्य अव्ययपदानि पूर्वं भवन्ति, समासः भवति। तस्मात् परस्य त्वप्रत्ययस्य स्थाने ल्यप् इति आदेशः भवति इति सूत्रार्थः भवति। तदेव तत्र सिद्धान्तकौमुद्यां भवन्तः पश्यन्तु, किं लिखितमस्ति पश्यतु। अव्ययपूर्वपदे अनै समासे त्वः ल्यप् आदेशः भवति इति तत्र सूत्रार्थः भवति। एवं सूत्रार्थः अस्ति। पश्यतु, तत्र एतस्य उदाहरणं वयं पश्यामः। तत्र सिद्धान्तकौमुद्यां प्रकृत्या इति उदाहरणं दत्तमस्ति। प्रकृत्या इति उदाहरणं तत्र दत्तमस्ति।
प्रकृत्या इति उदाहरणं कथं भवति इति वयं पश्यामः। एकम् उदाहरणं पर्याप्तं भवति, कारणं वयं रूपाणाम् अस्माकम् उत्तमपरिचयः अस्ति। तत्र प्र इति अव्ययम् अस्ति, प्र इति अव्ययं, तदनन्तरं कृ इति धातु, तस्मात् तदा वयं जानीमः त्वा इति प्रत्ययः। तत् विशेषतया वक्तव्यं नास्ति। समानकर्तृकयोः पूर्वकाले, समानकर्तृकयोः पूर्वकाले इति सूत्रेण तत्र किं भवति, त्वा प्रत्ययः भवति। त्वा प्रत्यये ककारस्य लोपः त्वा इति अवशिष्यते, प्र कृ त्वा इति तिष्ठति। प्र कृ त्वा इति स्थिते तत्र वयं जानीमः, तत्र तु न भवति, अनिट् धातुः अस्ति। त्वा इत्यस्य अर्धधातुकसंज्ञा तत्र गुण என்ன கலர்னு சொல்லு. कृपया भवन्तः எடுத்து விட்டாதான் அடங்கோ. என்ன கலர் ட்ரெஸ்? என்ன வேணும்? என்ன பிரஷ்னு சொல்லு. பச்சை கலர்ல பைசா இங்க தான் இருக்கும்னு நினைக்கிறேன். अरे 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 அதான் என் பிரஷ் போட்டோம் பிரஷ். कृपया म्यूट कुर्वन्तु। अस्तु, आम्, तत्र एवमस्ति, पश्यतु, प्राकृत्वा इति अस्ति। प्राकृत्वा इति स्थिते तत्र पश्यतु, इदानीं प्र इति उपसर्गः अस्ति अथवा अव्ययमस्ति, कृ इति पदमस्ति। तत्र वयं जानीमः, तत्र उपपदसमासः भवति। उपपदसमासः भवति चेत् प्रा कृ इति भवति, इति उपपदसमासः भवति। तदनन्तरं त्वा इति प्रत्ययः, त्वा प्रत्ययस्य स्थाने इदानीं किं भवति, ल्यप् इति आदेशः भवति। ल्यप् इति आदेशः भवति। ल्यप् आदेशे तत्र प्रा कृ इति भवति। ल्यप् आदेशे लकारस्य लोपः भवति, पकारस्य च लोपः भवति। तर्हि किम् अवशिष्यते, प्र कृ य इति भवति। प्र कृ य इति भवति। प्र कृ य इति स्थिते तत्र वयं जानीमः, तत्र प्र कृ इति जानीमः। अनन्तरं ल्यप् इति कृत् प्रत्ययः अस्ति। ल्यप् इति कृत् प्रत्ययः अस्ति। त्वा इत्यस्य स्थाने आगतः प्रत्ययः ल्यप् प्रत्ययः, तत् पित् अस्ति, पकारः इत् अस्ति। ल्यप् इत्यत्र पकारः इत् अस्ति। पकारः इत् अस्ति चेत्, कृत् प्रत्ययः पित् अस्ति चेत् वयं जानीमः, ह्रस्वस्य पीति कृति तुक् इति तुक् आगमः भवति। ह्रस्वस्य पीति कृति तुक् इति तुक् आगमः भवति। तुक् आगमः भवति चेत् एवं भवति, एवं भवति। तुक् इत्यस्य अनुबन्धलोपे त इति अवशिष्यते। तर्हि प्र कृ त य इति भवति। तत्र किं भवति, एवं मिलित्वा प्रकृत्य इति भवति। प्रकृत्य इति तस्य मिलित्वा रूपं भवति। तस्मात् वस्तुतः प्रातिपदिकसंज्ञा भवति, सुप्रत्ययः भवति, अव्ययमिति कृत्वा सुप्रत्ययस्य लोपः भवति। तर्हि प्रकृत्य इति रूपं भवति। इति तत्र एकं रूपं तत्र दर्शितमस्ति। भवन्तः पश्यन्तु, तत्र एतदस्ति तुक् इति प्रकृत्य इति पश्यतु। अनञ्समास अव्ययपूर्वपदे अनन्यसमासे तो ल्यप् आदेशः स्यात्, तुक् आगमः प्रकृत्या इति रूपं भवति। तत्र पुनः यदा नैपूर्व इति किमर्थम्, अनैपूर्व इति किमर्थम् इति दलप्रयोजनम् उक्तं। तत्र किमर्थम् अनञ्पूर्वम् इति उक्तमस्ति, अनञ्पूर्वम् इत्यस्य कः लाभः, तर्हि तत्र उक्तमस्ति, यदि नै भवति पूर्वं, नै पूर्वं भवति, तत्र तु अयं नियमः न भवति। नै पूर्वे अस्ति चेत् तत्र न भवति। तत्र पश्यतु, इदानीं नै इति भवति चेत् किं भवति, अत्र यदा आ भवति खलु, नै पूर्वकत्वम् इत्युक्ते आ भवति। आ भवति चेत् आ कृ इति भवति, तस्मात् त्वा भवति।
तत्र किं न भवति तत्र लेप् न भवति तत्र लेप् न भवति तत्र किं भवति अकृत्वा इत्येव रूपं भवति एवमेव रूपं भवति अकृत्वा इत्येव रूपं भवति तत्र त्वा इत्यस्य स्थाने लेप् न भवति किमर्थम् इत्युक्ते अत्र नै अस्ति पूर्वं नै विहाय अन्य अव्ययानां योगे किं भवति अन्य अव्ययैः सह समासे तत्र लेप् भवति इति तद् दर्शयितुम् आचार्यः सूत्रे एतस्य पदस्य प्रयोगः कृतः तत्र कृतवान् अस्ति अनन्यिकिम् अनन्यिति तस्य प्रत्युदाहरणं दर्शितं तत्र अकृत्वा इति तत्र उदाहरणं प्रत्युदाहरणं तत्र दर्शितम् इदानीम् अहम् आरम्भे उक्तवान् पर्युदासग्रहणम् इति उक्तवान् तत्र पर्युदासग्रहणम् इत्यस्य किमस्ति पर्युदासग्रहणम् इति तत्र उक्तं तद्भिन्न तत्सदृश इति ग्रहणं भवति इति उक्तं यदा अन्यथा केवलं यदि एवम् अर्थः नै विहाय अन्यत् किमपि पूर्वमस्ति तर्हि तत्र तु तथा अर्थः नास्ति नै विहाय अव्ययो वा अथवा अन्यरूपाणि वा भवन्तु पूर्वमस्ति चेत् लेप् भवति इति नास्ति पर्युदासग्रहणस्य विशेषार्थः अस्ति तद्भिन्न तत्सदृश इति अर्थः भवति प्रसज्यप्रतिषेधार्थं स्वीकरोति चेत् तथा अर्थः नास्ति तत्र केवलम् एषः अर्थः भवति नै विहाय अन्यत् किमपि भवतु नै विहाय अन्यत् यत्किमपि समासः भवतु तत्र तत्र लेप् भवति इति भवति तदेव प्रसज्यप्रतिषेधस्य दोषः अत्र पर्युदासग्रहणेन तत्र कः अर्थः भवति तद्भिन्न नै भिन्न तत्सदृश नै इत्यस्य सादृश्यं नाम अव्ययत्वं तर्हि नै विहाय अन्यत् किमपि अव्ययं भवति पूर्वं तर्हि तत्र लेप् भवति अन्य नामरूपं भवति तर्हि तत्र तु लेप् न भवति तदेव तत्र दर्शयति प्रत्युदाहरणं पश्यतु परमकृत्वा इति उदाहरणं परमकृत्वा इत्यत्र किमस्ति परम इति शब्दः अस्ति परमकृत्वा इत्यत्र परमकृत्वा इति समासः अस्ति तत्र परमकृत्वा इत्यत्र समासः तु अस्ति परन्तु परमशब्दः नञ् भिन्नमस्ति तदपि सत्यं नञ् भिन्नमस्ति परन्तु नै सदृशं नास्ति इत्युक्ते तद् अव्ययं नास्ति परमशब्दः अव्ययपदं न तदेव तत्सादृश्यं तत्र नास्ति तद् भिन्नत्वमस्ति नै इत्यस्य भिन्न यदि प्रसज्यप्रतिषेधं स्वीकरोति प्रसज्यप्रतिषेधः इत्यर्थं स्वीकरोति तत्र केवलं नै भिन्नत्वमेव आश्रयते तत्सदृशत्वं न आयाति इत्युक्ते नै विहाय अन्यत् किमपि भवति समासे तत्र सर्वत्र किं भवति लेप् भवति अत्र तथा न भवति पर्युदासाश्रयणेन तत्र किं न भवति अन्येषां शब्दानां योगे लेप् न भवति केवलम् अव्ययस्य योगे एव भवति तस्मात् परमशब्दः न अव्ययमस्ति तत्सादृश्यत्वं नास्ति तत्सादृश्यत्वं नास्ति इति कृत्वा तत्र परमशब्दः अव्ययपदं नास्ति अतः ल्यपादेशः न भवति तस्मात् परमकृत्वा इत्येव रूपं भवति न तु परमकृत्य इति परमकृत्वा इति रूपं भवति तदेव तस्य रहस्यमस्ति परमकृत्वा इति भवति तस्य विवरणम् अस्ति तावद् एतस्य विवरणं कृत्वा वयम् अग्रे गच्छामः तत्र एतस्मिन् प्रकरणे पुनः अग्रिमं सूत्रं प्रति गच्छामः अत्र एतावदेव विवरणम् अस्ति एतावद् विवरणं कृत्वा अग्रिमं सूत्रमस्ति अग्रिमसूत्रं पश्यामः एकक्षणं षत्वतुकोरसिद्धः इति अस्ति षत्वतुकोरसिद्धः इति अग्रिमं सूत्रमस्ति तत्र एवमस्ति असिद्धविषयः अस्ति षत्वतुकोरसिद्धः इति अस्ति एतत् किञ्चित् विवरणं कर्तव्यमस्ति एतदपि किञ्चित् द्वित्रिसूत्राणि किञ्चित् उपरितनशास्त्रविषयाणि सन्ति तत्र किञ्चित् विवरणं करणीयमेव भवति तद् यावदहं
पूर्णं कर्तुं न शक्नोमि, कारणं बहु दीर्घ विषयाः अत्र चर्चिताः सन्ति, परन्तु यदा आवश्यकम् अहं प्रतिपादयामि, कारणं अयं विषयः किञ्चित् पूर्वतनविषयः, अनन्तरम् अपरशास्त्रग्रन्थानामपि विषयः अस्ति अत्र, तथापि किञ्चित् वदामि। सूत्रमस्ति षत्वतुकोर असिद्धः इति अस्ति। कुत्रचित् शास्त्रे कश्चन टेक्निक् आचार्यः उपयोगं कृतवान् अस्ति, असिद्धत्वम् इति। वयं जानीमः पूर्वत्रासिद्धम् इति एकं सूत्रम् अस्माभिः श्रुतं स्यात्। असिद्धवदत्राभात् इत्यपि एकं सूत्रम् अस्माभिः श्रुतं कदाचित् स्यात्। पूर्वत्रासिद्धम् इति सूत्रं तु सर्वे जानन्ति, ये अत्र उपविष्टाः सन्ति ते सामान्यतः सर्वे लघुसिद्धान्तकौमुद्याः कानिचन केषाञ्चन प्रकरणानां ज्ञानं तु भवति, तर्हि पूर्वत्रासिद्धम् इति सूत्रं तु आगतं स्यात्। आचार्यः कुत्रचित् प्रक्रियासिद्धिनिमित्तं, कारणं कौमुदी इत्यस्य विषयस्य मुख्यतः तत्र किमस्ति, प्रक्रियादृष्टिः अस्ति। तर्हि प्रक्रियादृष्ट्या पाणिनी अष्टाध्याय्याम् अपि एवमेवमस्ति, सर्वसूत्राणामपि रचना तु रूपसिद्धिनिमित्तमेव अस्ति। सम्प्रदायः भिन्नः अस्ति विवरणस्य। सिद्धान्तकौमुद्यां भिन्नः प्रकारः, काशिकायां भिन्नः प्रकारः। अत्र कुत्रचित् यदा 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 प्रक्रिया भवति, सूत्राणां प्रवृत्तिः भवति, तर्हि केषाञ्चन विशेषु सूत्राणां प्रवृत्तेः असिद्धत्वं प्रतिपाद्यते। असिद्धत्वं नाम तत् सूत्रं प्रवृत्तम् इति अपरस्य सूत्रस्य दृष्ट्या न भवति। अर्थात् तत्र किमपि कार्यं कस्यचित् विधिसूत्रस्य प्रवृत्तिः कुत्रचित् भवति, परन्तु अपरस्य विधिसूत्रस्य दृष्ट्या पूर्वं यस्य विधिसूत्रस्य प्रवृत्तिः जाता सा प्रवृत्तिः असिद्धा भवति, अर्थात् तद् नास्ति इति भवति। अर्थात् तत्र यथा पूर्वं भवति, अहम् उदाहरणेन दर्शयामि। तत्र एवं वदति चेत् तद् अवगन्तुं किञ्चित् कष्टं भवति। तत् कथं भवति इति अहं दर्शयामि। तदनन्तरं वयम् अत्र एतस्य अप्लिकेशन् कुर्मः। तत्र भवतां पुस्तके एकम् उदाहरणं दत्तमस्ति, तद् वयं पश्यामः। को असिचत् इति एकम् उदाहरणम् अस्ति। पश्यतु, को असिचत् इति उदाहरणम् अस्ति। तत् स्वीकृत्य वयं पश्यामः। को असिचत् इत्यत्र कथं भवति इत्युक्ते, किञ्चित् ध्यानेन भवन्तः शृण्वन्तु, कारणम् एतस्य द्वितीयवारं विवरणम् इति न भवति। एकवारमेव प्रवचनं भवति, तदनन्तरं पुनः रिपिटेशन् न भवति, कारणं किञ्चित् दीर्घः विषयः। तस्मात् ये दूरवाणी केवलम् ओन् कृत्वा स्थापयित्वा स्वकार्यं कुर्वन्ति ते तु अवगन्तुं कष्टम् अनुभवन्ति। तत्र एवं पश्यामः। तत्र एवमस्ति, को असिचत् इत्यत्र भवन्तः जानन्ति किं शब्दः अस्ति। किं शब्दात् पुल्लिङ्गे किं भवति, कः इति रूपसिद्धिः भवति। एतत् जानन्ति। किम् इति शब्दः मूलशब्दः, प्रकृति प्रातिपदिकं, तस्मात् पुल्लिङ्गे प्रथमा एकवचने किं भवति, कः इति रूपमस्ति। अनन्तरं शिचक्षरणे इति एकः धातु, शिच धातु, शिचक्षरणे इति धातु, तस्मादेव सिच इति भवति। मूलधातुः अस्ति शिच, शिच इति मूलधातु। भवन्तः जानन्ति धातोः प्रथमः शकारः भवति, तस्य सकारः भवति, धात्वादेः शः सः इति सकारः भवति। तर्हि तस्य सिच धातोः लुङ् लकारः, लुङ् लकारे किं रूपं भवति इत्युक्ते एवं रूपं भवति। किमस्ति, असिचत् इति रूपं भवति। लुङ् लकारः कस्य, सिच धातोः लुङ् लकारे असिचत् इति रूपं भवति। इदानीं वयं पश्यामः।
अत्र इदानीं का कः असिचत् इति अस्ति, कः असिचत् इति अस्ति। तत्र सन्धिनियमानुसारम् अत्र विसर्गस्य स्थाने सकारः पुनः भवति, विसर्जनीयस्य सः इति नियमः। तदाधारेण अत्र एवं भवति, कस् असिचत् इति भवति, एवं भवति, एवं भवति। एकैक स्टेप् वयं पश्यामः। कस् असिचत् इति तत्र कः नियमः? सन्धिनियमः, विसर्जनीयस्य सः इति सन्धिनियमः। तदाधारेण तत्र एवं भवति, कस् असिचत् इति भवति। सकारस्य किं भवति? ससजुषो रुः इति सूत्रेण पुनः तत्र ऋत्वं भवति। ऋत्वं भवति चेत् तत्र किं भवति? कार्य असिचत् इति भवति, असिचत् इति भवति। तत्र एकः नियमः अस्ति, एतत् सर्वं भवन्तः नोट् कृत्वा स्थापयन्तु, अनन्तरं पश्यन्तु, कारणम् एकैकं सूत्रम् अहं वक्तुं न शक्नोमि। एतत् सर्वं सन्धिविषयसूत्राणि। हसिच इति एकं सूत्रमस्ति, हसिच। हसिच इति सूत्रेण तत्र रेफस्य स्थाने उकारः आदेशः भवति। तर्हि तत्र एवं भवति इति, एवं भवति, क उ असिचत् इति भवति, राइट। इदानीं हसिच इति सूत्रेण तत्र उत्वं भवति, क उ असिचत् इति भवति। तत्र पुनः किं भवति? तत्र कोसिचत् इति भवति, गुणः भवति, क प्लस् उ गुणः भवति। तर्हि किं भवति? को कोसिचत् इति भवति। किञ्चित् वयं ध्यानेन पश्यामः। कोसिचत् इति अभवत्। कोसिचत् इति भवति चेत् तत्र एङपदान्तात् अति इति एकं सूत्रम्। एङपदान्तात् अति इति सूत्रेण तत्र किं भवति? पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः भवति चेत् अकारः अकारः भवति, अकार ओकारयोः स्थाने एकादेशः भवति, को इति भवति। तर्हि एवं भवति, वयं जानीमः। तत्र एवमस्ति, को असिचत् इति भवति। यथा पश्यतु, अत्र एवं भवति, को सिचत् इति भवति, एवं पश्यतु, एवं रूपं भवति, राइट। इति तदेव रूपं कोसिचत् इति तत्र उदाहरणे दत्तमस्ति। भवतां पुस्तके पश्यतु, कोसिचत् इति रूपं दृश्यते। तस्य प्रक्रिया एवम् अस्ति। कोसिचत्, कः असिचत् इत्यर्थे तत्र समासः सन्धि इत्यादि सन्धि भूत्वा कोसिचत् इति भवति। तत्र पश्यतु, को इत्यत्र ओकारः अस्ति, को इत्यत्र ओकारः अस्ति। ओकारः इति इन् प्रत्याहारे अन्तर्भवति, इन् प्रत्याहारे अन्तर्भवति। भवन्तः जानन्ति, इण्कोः इण्कवर्गाभ्यां परस्य सस्य शकारादेशः भवति इति तत्र सूत्रमस्ति। षत्वविधिनिमित्तं नियमः अस्ति। इन् प्रत्याहारः कवर्गः, इन् कवर्गाभ्यां परस्य सकारस्य शकारः भवति इति षत्वनियमः अस्ति। तत्र एवम् अन्यदपि अस्ति। तत्र एवमस्ति, तत्र पश्यतु, तत्र आदेशप्रत्ययोः इति अस्ति। को इत्यत्र ओकारः, को इत्यत्र ओकारस्य इन् इति कृत्वा तत्र किं भवितुमर्हति? सकारस्य स्थाने आदेशप्रत्ययोः इति सूत्रेण तत्र षकारादेशः भवितुमर्हति। तर्हि कोषिचत् इति रूपं भवितुमर्हति। कोषिचत् इत्यस्य स्थाने किं रूपं भवितुमर्हति? कोषिचत्
इति रूपं भवितुम् अर्हति। सकारस्य षकारादेशः भवितुम् अर्हति। तर्हि इदानीं पश्यतु, तत्र एवमस्ति, अस्मिन् सन्दर्भे वस्तुतः तत्र षकारादेशः अनिष्टः अस्ति, अनिष्टं रूपं भवति। तत्र कोऽसिचित् इत्येव अस्ति, परन्तु आदेशप्रत्ययोः इति सूत्रस्य प्रवृत्ति तत्र भवितुम् अर्हति। कारणं तत्र इण् कवर्गाभ्यां परस्य इति नियमः अस्ति। तद् आधारेण तत्र सकारस्य स्थाने षकारः भवति। आचार्येण तत्र कृतं सूत्रमस्ति तत्र। तर्हि तस्य सूत्रस्य प्रवृत्ति निषेधः कथं भवति इति प्रश्नः। अतः तत्र षकारः अपेक्षितः नास्ति। तर्हि तत्र आचार्यस्य इदम् अयं नियमः अस्ति। तत्र किं भवति, षत्वविषयः यत्र भवति, तुक् विषयः यत्र भवति, तुकागमविषयः यत्र भवति, तत्र एकादेशशास्त्रम् असिद्धं भवति इति अस्ति। एकादेशशास्त्रम् असिद्धं भवति इति अस्ति। एकादेशशास्त्रम् इत्युक्ते कः एकादेशशास्त्रमस्ति? तत्र एतदस्ति, पश्यतु। एकादेशशास्त्रं नाम को असिचत् इति सूत्रेण, को असिचत् इति स्थिते एङपदान्तात् अति इति सूत्रेण तत्र किं भवति, अत्र एकशेषः भवति। एकशेषः इति पूर्वरूप एकशेषः भवति। अर्थात् ओ इति अस्ति, अत्र के वर्णाः सन्ति, ओ इति वर्णः अस्ति, अ इति वर्णः अस्ति। तद् मिलित्वा किं भवति, पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः इत्युक्ते द्वयोर्वर्णयोर्मध्ये केवलम् एकः वर्णः अवशिष्यते, तद् एकशेषनियमः, ओ इति नियमः। तर्हि एकशेषनियमः असिद्धः भवति इति अस्ति। कुत्र कुत्र कस्मिन् सन्दर्भे? षत्वविषये, यत्र षत्वविधिः भवति, यत्र तुकागमविधिः भवति, तत्र किम् असिद्धमस्ति? एकशेषविधि असिद्धमस्ति इति उक्तम्। इत्युक्ते तत्र एकशेषः जातः इति आदेशप्रत्ययोः इति सूत्रस्य दृष्ट्या असिद्धमस्ति। इत्युक्ते यत्र एकशेषविधिः भवति तत्र षत्वविधायकसूत्रस्य दृष्ट्या तद् असिद्धमस्ति। इत्युक्ते तद् न जातम् इत्येव अस्ति। इत्युक्ते आदेशप्रत्ययोः इति सूत्रस्य दृष्ट्या अत्र कोऽसिचत् इति न जातमस्ति, को असिचत् इत्येव अस्ति तस्य दृष्ट्या। कारणं तदेव असिद्धत्वम् इति। असिद्धत्वं नाम अत्र एकशेषः जातः इति कस्य सूत्रस्य दृष्ट्या न भवति? आदेशप्रत्ययोः इति षत्वविधायकसूत्रस्य दृष्ट्या अत्र एकशेषः न जातः इति गणनीयं। तदेव एतस्य सूत्रस्य, स एव एतस्य सूत्रस्य अर्थः। पश्यतु, षत्वतुकोरसिद्धः इति। अर्थात् यत्र षत्वविषयः भवति, यत्र तुक् विषयः भवति, तत्र किम् अस्ति? एकादेशशास्त्रस्य असिद्धत्वम् अस्ति इति सूत्रार्थः। पश्यतु, अत्र एकः पूर्वपरयोः अस्मिन् अधिकारे। तर्हि एकशेषः इति कुत्र भवति? एकशेषविधिः भवति एकः पूर्वपरयोः इति सूत्रम्। तस्य अधिकारे अस्ति एकशेषः। अर्थात् द्वयोर्वर्णयोः विषये एकवर्णः भवति, सः एकशेषः इति। तर्हि यत्र एकः पूर्वपरयोः इति अस्मिन् अधिकारे उक्तः एकादेशः षत्वार्थं तुकार्थात्मनं च असिद्धः अस्ति इति सूत्रार्थः। इति ज्ञातम्। इदानीं तत्र तुकागमनिमित्तमपि एषः विषयः एवमस्ति। यत्र एकशेषः भवति, तत्र एकशेषः भवति चेदपि तुक् आगमविषयः यत्र भवति तत्र तु एकशेषः न जातः इत्येव स्वीकर्तव्यम्। एकशेषः न जातः इत्येव तत्र स्वीकर्तव्यम्। एकशेषः असिद्धः तत्र पश्यतु, यदा तत्र असिद्धवचनम् इति अस्ति, यदा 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 अत्र उदाहरणाय एतत् पश्यतु, को अस्या इति शब्दस्य सिद्धिः भवति। पश्यतु, अत्र को अस्य
इति अत्रापि एवमेव अस्ति क सु अस्य क र अस्य क उ अस्य अनन्तरं को अस्य इति भवति तत्र एकपदान्तादति इति सूत्रेण तत्र एकादेशः कोस्य तत्र कोस्य इति स्थिते सकारस्य षकारः भवितुम् अर्हति आदेशप्रत्ययोः इति तत्र सकारस्य इन्कोः इति आदेशप्रत्ययोः इति सकारस्य मूर्धन्यादेशः भवितुम् अर्हति तत्र कोष्य इति भवितुम् अर्हति परन्तु न भवति किमर्थं न भवति तत्र को अस्य इत्येव आदेशप्रत्ययोः इति सूत्रस्य दृष्ट्या अस्ति एकशेषः जातः सन्धि जातः सः विषयः आदेशप्रत्ययोः इति सूत्रस्य दृष्ट्या तत्र आदेशप्रत्ययोः इति सूत्रस्य दृष्टि निमीलिते कारणं तस्य न तस्य सूत्रस्य दृष्ट्या अयं किं वदामः एकशेष विषयः असिद्धः तत्तु न ज्ञायते इति तस्य आशयः तत्र एवमस्ति तस्य विवरणम् एकवारं भवन्तः अवगमनाय पठन्ति चेत् पश्यतु अत्र अन्तिमसोपाने ओकार अकारयोः एकादेशे कृते ओकारः सिद्ध्यति अन्तिमम् अयम् ओकारः आदिवद्भावेन उत्तरपदस्य आद्यवयवरूपेण स्वीक्रियते चेत् ओ अस्य इति शब्दः उत्तरपदत्वं प्राप्नोति को अस्य इति भवति ओस्य तत्र विद्यमानस्य षष्ठी एकवचनस्य स्य प्रत्ययस्य अपदादिसकारात् तत्र किं भवति इण्कोः इत्यधिकारे आदेशप्रत्ययोः इति सूत्रेण सकारस्य मूर्धन्यादेशः सम्भवति अत्र कोस्य इति परन्तु अत्र अयम् ओकारः एकपदान्तात् अति इत्यनेन ओकार अकारयोः एकादशरूपेण सिद्ध्यते अतः अयं प्रकृतसूत्रेण षत्वार्थम् असिद्धः वर्तते अत्र षत्वार्थम् असिद्धः अस्ति अनेन प्रकारेण अत्र आदेशं निमित्तरूपेण स्वीकृत्य प्राप्तम् अनिष्टं षत्वं प्रतिषिध्यते एतद् असिद्धवचनम् आदेशलक्षणप्रतिषेधार्थम् इत्यस्य उदाहरणं तत्र एतद् महत्त्वपूर्ण एकः विषयः शास्त्रविषयः किञ्चित् पारिभाषिकः विषयः एषः तर्हि भवन्तः ज्ञातवन्तः इदानीम् असिद्धत्वम् इति एवं भवति एतदेव वयं पूर्वत्र असिद्धम् इत्यत्रापि पठितवन्तः असिद्धवदत्राभाद् इत्यत्रापि वयं पठितवन्तः तादृशम् असिद्धविधायकम् अन्यानि अपि असिद्धविधायकानि सूत्राणि सन्ति असिद्धत्वविधायकं सूत्राणि सन्ति अत्र सन्दर्भानुसारं षत्वतुकोरसिद्धः इति सूत्रम् अत्र चर्चितमिदानीम् एतस्य सूत्रस्य चर्चा अत्र षत्वनिमित्तं नास्ति अत्र तु तुक् विषयः अस्ति कारणम् अत्र अस्माकं ह्रस्वस्य पितिकृति तुक् इति तुक् विषयः अत्र भवति परन्तु अहं तत्र आचार्यः एतद् उदाहरणं तत्र दर्शितवान् सिद्धान्तकौमुद्यां तस्मात् अनन्तरम् एतद् अवगन्तव्यं तत्र षत्वविषयः कः एतत् सर्वं भवन्तः पठितुं शक्नुवन्ति अनन्तरं सिद्धान्तकौमुद्याः एतद् भवद्भिः पठनीयम् एतत् सर्वम् इदानीं पाठयितुं वक्तुं मम समयः नास्ति एतत् सर्वं भवद्भिः अनन्तरं यदा एतत् सूत्रं स्वीकृत्य अष्टाध्यायी.com मध्ये भवन्तः पठितुं शक्नुवन्ति एतत् सर्वं दीर्घविवरणमस्ति एतस्य सूत्रस्य विषये सिद्धान्तकौमुद्यां तु एवं दत्तमस्ति षत्वे तुकि च कर्तव्ये एकादेशशास्त्रम् असिद्धं स्यात् इति एतावत्पर्यन्तम् इदानीम् अस्माभिः चर्चितं षत्वे तुकि च कर्तव्ये एकादेशशास्त्रम् असिद्धं स्यात् इति उक्तं तत्र एतस्य विवरणं मया कृतं कस्य विवरणं षत्वविषये मया विवरणं कृतम् इदानीम् अस्माभिः तुक् आगमविषये चर्चा करणीया तुक् आगमविषये अपि अस्माभिः चर्चा करणीया तदेव इदानीं पश्यामः वयम् अत्र अधि इति उपसर्गः अधि उपसर्गपूर्वक इङ् अध्ययने इति धातु पश्यतु इदानीम् एतत् समाप्तम् एतत् इदानीम् अहं निष्कासयामि किमस्ति अधि उपसर्गः अधि उपसर्गपूर्वक इङ् अध्ययने इति धातु अधीते इति वयं जानीमः अधीते इति रूपं भवति अति उपसर्गः अस्ति इ इति धातुः अस्ति तस्मात् तत्र किं भवति त्वा प्रत्ययः भवति त्वा प्रत्ययः भवति
त्वा प्रत्ययः भवति चेत् एवं रूपं भवति त्वा इति भवति। इदानीं समासः अस्ति, उपपदसमासः अस्ति। उपपदसमासः अस्ति इति कृत्वा तत्र त्वा इत्यस्य स्थाने ल्यप् आदेशः भवति। तर्हि किं भवति? अधि इ अनन्तरं य इति भवति। ल्यप् भवति चेत् य इति भवति। ल्यप् इति लकारपकारयोः लोपः। तर्हि अधि इ य इति अस्ति। अधि इय इति पठतु। अधि इ इति तत्र सवर्णदीर्घः भवति। अधि प्लस् इ इति एकादेशः भवति। पुनः एकादेशशास्त्रम् अकस्सवर्णे दीर्घः, अकस्सवर्णे दीर्घः, अकस्सवर्णे दीर्घः इति सूत्रेण तत्र किं भवति? दीर्घ एकादेशः भवति। अर्थात् इ अनन्तरम् इ इति मिलित्वा तत्र किं भवति? अधि इति एकादेशः भवति। अनन्तरं या भवति। इदानीं मम भवतां पुरतः प्रश्नः एवमस्ति। अधि उपसर्गपूर्वक इ धातोः त्वा प्रत्यये परे किं रूपमस्ति इति अस्माभिः प्रथमं ज्ञातव्यम्। अधीय इति रूपं भवति वा अधीत्य इति रूपं भवति वा तद् भवता ज्ञातव्यम्, अन्यथा कोऽपि लाभः नास्ति। वस्तुतः रूपद्वयम् अत्र दृश्यते। किं भवति? यदा इदानीं पश्यतु, इदानीं प्रश्नः एषः अस्ति। मूलतः शब्दः अस्ति, भवन्तः इदानीं तदा अहं प्रथमं वदामि, मूलतः अस्माभिः अपेक्षितं रूपमस्ति एतदस्ति। अधि उपसर्गपूर्वक इ धातोः त्वा प्रत्यये परे अधीत्य इत्येव रूपं भवति। अधीय इति रूपं न भवति, अधीत्य इत्येव रूपं भवति। प्रश्नः एषः, प्रश्नः इदानीं भवतां पुरतः स्पष्टः जातः। तुकागमः कस्मात् भवति? तुकागमस्य पित् अस्ति, तत्र ल्यप् अस्ति, चिन्ता नास्ति। पित् अस्ति, परन्तु ह्रस्वस्य इति अस्ति। अत्र ह्रस्वः अस्ति वा? अत्र ह्रस्वः नास्ति, अत्र दीर्घः अस्ति। पश्यतु, अत्र अधि इति दीर्घः अस्ति। यदि अधि इति दीर्घः अस्ति चेत् तत्र कथं तुकागमः भवति इति प्रश्नः। ह्रस्वस्य पितिकृति तुक् इति अस्ति। ह्रस्वस्य पितिकृति तुक् इति नियमः, न तु दीर्घस्य। अत्र तु अधि इति दीर्घः अस्ति, तर्हि अत्र तुकागमः भवति वा इति प्रश्नः अस्ति। तत्र अस्माकं पूर्वतनसूत्रविषयः भवति। तत्र पूर्वतनसूत्रे किम् उक्तं भवन्तः पश्यन्तु। तत्र षत्वे तुकि च कर्तव्ये यत्र तुकागम विषयः भवति तत्र च एकादेशशास्त्रम् असिद्धम् इति उक्तम्। तुकागमः यत्र भवति तत्र एकादेशशास्त्रम् असिद्धम्। तत् कथमस्ति? इदानीं तुकागम विषयः भवति चेत् अत्र दीर्घः नास्ति इत्येव चिन्तनीयम्। अत्र पश्यतु, अधि इति ह्रस्वः, इ इति ह्रस्वः, अत्र दीर्घादेशः न जातः इत्येव गणनीयम्। अर्थात् तस्य असिद्धत्वम् अस्ति। इत्युक्ते ह्रस्वस्य पितिकृति तुक् इति सूत्रस्य दृष्ट्या, ह्रस्वस्य पितिकृति तुक् इति सूत्रस्य दृष्ट्या अत्र दीर्घः न जातः, तदेव असिद्धत्वम्। दीर्घः न जातः इति ज्ञातव्यम् अस्माभिः। तर्हि तत्र असिद्धत्वम् अस्ति इति कृत्वा तत्र किं भवितुम् अर्हति? तत्र तुकागमः भवितुम् अर्हति। पश्यतु, अधि इति भवति, तुकागमः भवति, तदनन्तरं या इति प्रत्ययः, या इति प्रत्ययः भवति। तत्र पश्यतु, एवं तत्र अधीत्य इति तत्र रूपं प्राप्नोति इति कश्चन टेक्निक् अस्ति। एतत् आचार्यस्य प्रवृत्तिनिमित्तं, शब्दनिष्पत्तिनिमित्तं सूत्रेषु किञ्चित् पारिभाषिक प्रयत्नः एषः, टेक्निकल् प्रयत्नः एषः। तर्हि ह्रस्वस्य पितिकृति तुक् इति सूत्रेण, सूत्रस्य दृष्ट्या तत्र एकशेषः असिद्धः।
तर्हि एकशेषः कथमसिद्धः भवति तस्य कृते षत्वतुकोरसिद्धः इति सूत्रं तत्र भवति। षत्वतुकोरसिद्धः इति सूत्रं तत्र भवति इति आशयः। इदानीं तस्य विवरणं भवन्तः ज्ञातवन्तः इति मन्ये। तदर्थमेव तस्मादेव अधीत्य इति रूपं भवति। अन्यथा यदा अधीत्य इति रूपं तु न भवितुमर्हति। यदि कोऽपि प्रश्नान् पृच्छति भवन्तः एतद् उत्तरं वक्तव्यम्। अत्र कथम् अधीत्य इति भवति, अत्र दीर्घः अस्ति खलु, तर्हि तुकागमः कथं भवति, अधीय इत्येव भवति खलु, अधीत्य इति न भवति खलु इति प्रश्ने सति इदम् उत्तरम् एतस्य। तत्र पश्यतु, इतोपि एकमस्ति प्रेत्य इत्यपि अस्ति। प्रेत्य इत्यत्रापि एवमेवं भवति। अयं दीर्घः विषयः, बहु वेगेन गन्तुं न शक्यते, तस्मादेव अहं मन्दं वदामि। तत्रापि एवमेव अस्ति। प्र उपसर्गपूर्वक इण् गतौ इति धातु। प्र उपसर्गपूर्वक धातु अस्ति इण् गतौ इति धातु। एति इति भवन्तः जानन्ति, एति तदेव इण् गतौ इति धातु। एति इत्यस्मात् त्वा प्रत्ययः एवं भवति। अत्रापि एवमेवं विषयः भवति। अत्र पश्यतु, अत्र प्र इ त्वा भवति। तत्रापि प्र अनन्तरम् इ अनन्तरं ल्यप् ल्यप् अभवत्। त्वा इत्यस्य स्थाने ल्यप्, समासे अनञ् पूर्वे तो ल्यप्। प्र प्लस् इ गुणः भवति। प्र प्लस् इ गुणः भवति चेत् किं रूपं भवति? प्रे या इति भवति। इदानीम् अत्रापि सेम् विषयः, किं रूपं भवति? प्र उपसर्गपूर्वक इण् धातोः, इण् गतौ इति धातोः त्वा प्रत्यये परे प्रेय इति रूपं भवति वा, प्रेत्य इति रूपं भवति वा इति प्रश्नः। प्रेत्य इत्येव रूपं भवति। कारणं तत्र किं भवति, ह्रस्वस्य पितिकृति तुक् इति सूत्रस्य डैरेक्ट् प्रवृत्तिः न भवति। कारणम् एकारः अस्ति, एकारः दीर्घः अस्ति, अत्र ह्रस्वः नास्ति। तर्हि अत्रापि किं करणीयं भवति अस्माभिः? षत्वतुकोरसिद्धः इति सूत्रेण तत्र तुकागमविषये गुणः अपि एकशेषः, गुणः अपि एकादेशः भवति। एकादेशशास्त्रम् अस्ति खलु। यदा आद्गुणः इति सूत्रेपि पूर्वपरयोः एको गुणः आदेशः स्यात्, एकादेशः अस्ति। तर्हि एकादेशशास्त्रं तत्र किं भवति, एकादेशशास्त्रस्य असिद्धत्वम् अस्ति इति कृत्वा तत्र प्रे इति भवति, तुक् इति भवति, अनन्तरं या इति भवति, तुकागमः भवति। अत्र तेन किं भवति, प्रेत्य इति रूपं भवति। तस्मात् प्रत्यये विसर्गे प्रेत्य इति भवति। एतदेव अत्र एतत् उभयमपि अधीत्य इत्यत्रापि प्रेत्य इत्यत्रापि ह्रस्वस्य पितिकृति तुक् इति सूत्रेण अत्र तुकागमः भवति। तस्य कृते षत्वतुकोरसिद्धः इति असिद्धविधायकं सूत्रं तत्र प्रमाणम् इति तस्य अस्ति। एवम् अन्यरूपाणि अपि द्रष्टव्यानि। एतावदेव अद्य विवरणमस्ति। अग्रिमं सूत्रमपि किञ्चित् एवमेवम् असिद्धविषयः अस्ति, तद् वयं सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शांति।